ओम श्री गणेशाय नमः। अथ श्री पाप प्रशमन विष्णु स्तोत्र। पुलस्त्य उवाच नमस्तेस्तु जगन्नाथ देवदेव नमोस्तुते। वासुदेव नमस्तेस्तु बहुरूप नमोस्तुते। एकशृंग नमस्तुभ्यं नमस्तुभ्यं वृषाकपे। श्रीनिवास नमस्तेस्तु नमस्ते भूतभावन। विश्वक्सेन नमस्तुभ्यं नारायण नमोस्तुते। ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोस्तुते। यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोस्तुते। तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज। वरेण्य विष्णो वैकुंठ नमस्ते पुरुषोत्तम। नमो जयंत विजय जयानंता पराजित। कृतावर्त महावर्त महादेव नमोस्तुते। अनाद्याद्यंत मध्यांत नमस्ते पद्मजा प्रिय। पुरंजय नमस्तुभ्यं शत्रुंजय नमोस्तुते। शुभंजय नमस्तेस्तु नमस्तेस्तु धनंजय। सृष्टिगर्भ नमस्तुभ्यं शुचिस्रव पृथुस्रवः। नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः। नमः कमलनेत्राय कालनेत्राय ते नमः। कालनाभो नमस्तुभ्यं महानाभो नमो नमः। वृष्टिमूल महामूल मूलावास नमोस्तुते। धर्मावास जलावास श्रीनिवास नमोस्तुते। धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः। सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोस्तुते। गदाधर श्रुतिधर चक्रधारिन् श्रियोधर। वनमालाधर हरे नमस्ते धरणीधर। आर्चिषेण महासेन नमस्तेस्तु पुरुष्टुता। बहुकल्प महाकल्प नमस्ते कल्पनामुख। सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव। नीलरक्त महानील अनिरुद्ध नमोस्तुते। द्वादशात्मक कालात्मन सामात्मन परमात्मक। व्योमकात्मक सुब्रह्मन भूतात्मक नमोस्तुते। हरिकेश महाकेश गुडाकेश नमोस्तुते। मुंजकेश हृषिकेश सर्वनाथ नमोस्तुते। सूक्ष्म स्थूल महास्थूल महासूक्ष्म शुभंकर। श्वेतपीतांबरधर नीलवास नमोस्तुते। कुशेशय नमस्तेस्तु पद्मेशय जलेशय। गोविंद प्रीतिकर्ता च हंस पीतांबर प्रिय। अधोक्षज नमस्तुभ्यं क्षीरध्वज जनार्दन। वामनाय नमस्तेस्तु नमस्ते मधुसूदन। सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः। नमः सहस्रनेत्राय सोमसूर्यानलेक्षण। नमश्चाथर्वशिरसे महाशीर्षाय ते नमः। नमस्ते धर्मनेत्राय महानेत्राय ते नमः। नमः सहस्रपादाय सहस्रभुजमन्यवे। नमो यज्ञवराहाय महारूपाय ते नमः। नमस्ते विश्वदेवाय विश्वात्मन विश्वसंभव। विश्वरूप नमस्तेस्तु तत्तो विश्वमभूदिदम्। न्यग्रोधस्त्वं महाशाखस्त्वं मूलसुकुसुमार्चितः। स्कन्दपत्राङ्कुरलता पल्लवाय नमोस्तुते। मूलं ते ब्राह्मणा ब्रह्मन् स्कन्दस्ते क्षत्रियः प्रभो। वैश्याः शाखादलं शूद्रा वनस्पते नमोस्तुते। ब्राह्मणाः साग्नयो वक्त्राः दोर्दण्डः सायुधा नृपाः। पार्श्वाद्विषश्चोर्युगाज्जाताः शूद्राश्च पादतः। नेत्राद्वानुभूतुभ्यं पद्भ्यां भूः श्रोत्रयोर्दिशः। नाभ्याय भूदन्तरिक्षं शशाङ्को मनसस्तव। प्राणाद्वायुः समभवत् कामाद् ब्रह्मा पितामहः। क्रोधात् त्रिनयनो रुद्रः शीर्णोद्योः समवर्तत। इन्द्राग्निवदनात् तुभ्यं पशवो मलसम्भवाः। ओषध्यो रोमसम्भूता विराजस्त्वं नमोस्तुते। पुष्पहास नमस्तेस्तु महाहास नमोस्तुते। ओंकारस्त्वं वषट्कारो वषटत्वं च स्वधा सुधा। स्वाहाकार नमस्तुभ्यं हन्तकार नमोस्तुते। सर्वाकार निराकार वेदकार नमोस्तुते। त्वं हि वेदमयो देवः सर्वदेवमयस्तथा। सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा। नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः।
नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नेतिश्च पूज्योग्रो विश्वधार्यसि सृक्स्रुव परधामासि कपालो लोखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाता गेयस्तथा ध्यानं ध्येयो धातासि तेश्वरः ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं पुरोडाशस्त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारोऽथ षण्णाभिस्त्रिभ्यो द्विगयोस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तमा पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेश सूर्येशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरणमूर्तिस्त्वं ममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं च उपपातकः तथा अनीश सर्वपापेभ्यस्त्वामहं शरणं गतः इत्येतत् परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे स्थितोदके उपशान्तस्तथा जातो रुद्रः पापवशात्ततः एतत् पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे विमुक्तपापो युपशान्तमूर्तिः सम्पूज्यते देववरः प्रसिद्धेः श्रीनारायण सहस्रनाम स्तोत्रम् श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुमवापिकाक्षेत्रे जातं योगेश्वरं प्रति वीतिहोत्रो महायोगी वने योगेश्वरोऽभवत् हिमाचले बदर्यांसं तपस्तेपेति दारुणं सर्वयोगकलः प्रापं यथा शम्भुस्तथाभवत् तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत् ऊर्जा कृष्णाष्टमी जन्मं महोत्सवश्च यः कृतः शारदापूजनाद्यं च यन्नकूटमहोत्सवः एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ आययौ कुम्कुमवापी क्षेत्रे कृष्णनारायणं सहस्ररूपधरतासौ वीतिहोत्रः समाधिमान् मार्गशीर्षतृतीयायाम् अश्वपट्टसरत्तटे सेतुमाश्रित्य च न्यग्रो दस्याधोधान्निजासनं सहस्ररूपधरतासौ संकल्प्य निशसादः मम मूलस्वरूपं च गत्याश्लिष्येत रमापतिः ततः सहस्ररूपैश्चाश्लिष्येन्मां स प्रभुः पुनः ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे
निवत्सेत्र्य सदानुगः मोक्षं प्रसादयिष्येत्र बदर्यान प्रयोजनं न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः यत्रात्मनो भवेत् पुष्टिर् येन तरति सागरं यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेञ्जनः यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेञ्जनः यस्माच्छिक्षामवाप्येते श्वर्यं च मत्कृतिं तथा दिव्यभावमधिष्ठिष्ठेत् तं गुरुं त्वाश्रयेञ्जनः गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा औलिकिकेन शिष्येण लौकिका गुरवो धृताः ममाप्यलौकिकः सोऽयं कर्तव्यो भगवान् गुरुः यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते माता गुरुर्हि जानुदा पिता गुरुर्हि बीजदः अन्ये रक्षाकरः सन्ति देहस्य गुरवो हि ते भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि कलाकौशल्यशिक्षायां दातारो गुरवोऽपि च त एते देहयात्रायां भवन्ति गुरवः खलु आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः निर्मूलां वासनां कृत्वा परमेशप्रदर्शकः आत्मनां परमात्मानं प्रापको दिव्यमोक्षदः ब्रह्मलोकप्रेकश्च गुरुः श्रेष्ठतमो हि सः गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम् अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः गमयत्यक्षरं धाम रमयत्यपि धामिना गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान् साधुशीलो गुरुश्चापि नारायणः परो गुरुः भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः गुरोः साक्षात्कारयिता गुरुर्गुरुर्योत्रयः सः स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः गुरुः सर्वावताराणां सतीनां च सतां गुरुः ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्युवासिनां प्रजेशानां कर्मठानां भक्तानां च परो गुरुः गुरूणां यावतामग्र्यो नारायण गुरोर्गुरुः अनादि श्रीकृष्णनारायणः श्रीकृष्णवल्लभः श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां मया लब्धः समे पूर्णं करिष्यत्वेव मानसं निवत्स्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरं सञ्चिन्त्येति वीतिहोत्रो धाममग्नः सहस्रधा सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे स्नातारो गुरुः परश्चर्यं कस्येमानि समानि वै रूपाणि के चागता वै योगिनोऽत्र सहस्रशः
समवेशाः समदेहाः समागां सन्तिदसदृशाः समकेशाः समद्यानाः समानपरिमाणकाः भ्रातरो वा भावन्त्येते ताममुक्त्वा भवन्ति वा बदरीवासिनो वापि श्वेतमुक्तः किमागताः शङ्करस्य गणः किं वा देवास्तापसरूपिणः साध्या वा देवता यद्वा मेरुवासा हि तापसाः क एते तु भवेयुर्वै चन्द्रास्य भास्करप्रभाः ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः न वदन्ति न पश्यन्ति न प्राणान् चालयन्त्यपि स्थिरमौनाः स्थिरचिता ईश्वराः स्युश्च केन्विमे इत्येवं तर्कयन्तो वै कुम्कुमवापीका जनाः सङ्घर्षो वै समायान्ति द्रष्टुं कुतूहलान्विताः केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते अस्य दर्शनलाभार्थं नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे धुना ते दृश्यतां गताः रुद्रा सहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो दृष्टुमायान्ति सद्वरम् तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ति दिक्पालः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्रः सहस्रशः वैमानिकाः समायान्ति लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ति यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुः गान्धर्वा यक्ष्या वा धनदाश्च वा चरणाः पर्वतवासा मुनयो वा वनस्थिताः परं सदृश्यमेवैषाम् अपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतां ये वाक्ये वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्देवयोगेन पुण्यवद्भिः सुभाग्यैः अवश्यमेषां विज्ञानं क्षणेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः सङ्घर्ष एव प्रपश्यन्ते सरस्तीरे सहस्रयोगिनस्तदा अथ श्रीमद्बालकृष्णो नारायणगुरोर्गुरु समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दजानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समतोल्य समाहूय नाम्ना तं वीतिहोत्रकम् उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनां समाश्लिष्यद्धसंस्तूर्णं स्वयं सहस्रधाभवत् समुत्थितेः सहस्रश्व रूपैराश्लिष्यदच्युतः ततस्तूर्णं हरिश्चैकस्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावच्छे बालकृष्णोऽपि बभूव ऋषभो गुरुः वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठापरः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषु वीतिहोत्रोऽपि च गुरु वृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरं
त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परमेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्णनारायण त्वं परमेश्वरः अवताराः ऋषभाद्यास्तं वेव श्रीपतिविभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणं सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणं भूमा त्वं पुरुषसंज्ञः पुरुषोत्तम इत्यपि ब्रह्म विष्णुमहेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान् महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनो कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानामन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चासि त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रयस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मनमथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ये ज्ञेयमेव त्वमेवासि परमेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं शक्तिर्बलं त्वमेव च नीतिर्भक्तिर्वृषो रागो वैराग्यं च त्वमेव त्वं प्राणस्त्वं जीवनं च नेकधा चेकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमेश्वर्यं प्रभुत्वकं त्वं भोर्जलं भवास्तेजो नीलस्त्वं त्वं यथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं च षणात्रयं त्वं परीक्षातितीक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाडयं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेव अहं त्वं वीतिहोत्रस्त्वं त्वं गुरोः ऋषभस्तथा तवेवांशकलावेश विभूति सृष्टिजं त्विदं यत किञ्चिदृश्यते चापि भुज्यते लीलयेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिधं सदा दानमेव न तुन्यासं नापि कूसीदकं तथा यथेष्टविनियोगार्हं समर्पयामि मां त्वहं
इति स्तुत्वा राधिके सम्पातपादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थाय यदूर्ध्वकं समाश्लिष्य पुनर्हस्तौ दत्त्वा तस्य च मूर्धनि न्ययुक्तं वरलाभार्थं वीतिहोत्रं हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षं गमिष्यस्य शरं धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महर्तीर्थं ऋषभाख्यं सरोवरे वीतिहोत्राभिधं तीर्थं सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धं मोक्षदं शुभं हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासं वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिं योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च राधिके तत्र संस्नान्नाश्मेष्यन्ति पातकम् आर्द्रं शुष्कं महस्त्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज्जलपानादपि द्रुतं तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलं ऋषभस्यालमयं कर्तुर्मम धामाक्षरं भवेत् इत्येवं भगवानाह राधिके तीर्थवैभवम् पठनाश्रवणाच्चास्य भवेत् तत्तीर्थजं फलम् नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते एकशृङ्ग नमस्तुभ्यं नमस्तुभ्यं वृषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावन विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्य विष्णो वैकुण्ठ नमस्ते पुरुषोत्तम नमो जयंत विजय जयानन्ता पराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमद्यान्त नमस्ते पद्मजाप्रिय पुरञ्जय नमस्तुभ्यं शत्रुञ्जय नमोऽस्तु ते शुभञ्जय नमस्तेस्तु नमस्तेस्तु धनञ्जय सृष्टिगर्भ नमस्तुभ्यं शुचिस्रव पृथुस्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभ नमस्तुभ्यं महानाभ नमो नमः वृष्टिमूल महामूल मूलावास नमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते गदाधर श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणीधर आर्चिषेण महासेन नमस्तेस्तु पुरुष्टुतां बहुकल्प महाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते द्वादशात्मक कालात्मन् सामात्मन् परमात्मक व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते हरिकेश महाकेश गुडाकेश नमोऽस्तु ते मुञ्जकेश हृषिकेश सर्वनाथ नमोऽस्तु ते सूक्ष्म स्थूल महास्थूल महासूक्ष्म शुभंकर श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविंद प्रीतिकर्ता च हंस पीताम्बर प्रिय अधोक्षज नमस्तुभ्यं क्षीरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते मधुसूदन सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः नमः सहस्रनेत्राय सोमसूर्यानलेक्षण
नमश्चाथर्वशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वमभूदिदम् न्यग्रोधस्त्वं महाशाखस्त्वं मूलसुकुसुमार्चितः स्कन्दपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्दस्ते क्षत्रियः प्रभो वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयो वक्त्राः दोर्दण्डः सायुधा नृपाः पार्श्वाद्विषश्चोर्युगाज्जाताः शूद्राश्च पादतः नेत्राद्वानुभूतुभ्यं पद्भ्यां भूः श्रोत्रयोर्दिशः नाभ्याय भूदन्तरिक्ष्यं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्णोद्योः समवर्तत इन्द्राग्निवदनात्तुभ्यं पशवो मलसम्भवाः ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहासनमस्तेस्तु महाहासनमोऽस्तु ते ओङ्कारस्त्वं वषट्कारो वषटत्वं च स्वधासुधा स्वाहाकारणमस्तुभ्यं हन्तकारणमोऽस्तु ते सर्वाकारनिराकार वेदकारणमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नेतिश्च पूज्योग्रो विश्वधार्यसि सृक्स्रुव परधामासि कपालो लोखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाता गेयस्तथा ध्यानं ध्येयो धातासि तेश्वरः ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा दीक्षा त्वं त्वं पुरोडाशस् त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निरयनः सहस्रार्केन्दुरूपवान् द्वादशारोऽथ षण्णाभिस्त्रिभ्योः द्विगयोस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तमा पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेश सूर्येशस्त्वं नमोऽस्तु ते अश्ववक्त्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरणमूर्तिस्त्वं ममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तु ते महापातकः त्वं च उपपातकः तथा अनीशा सर्वपापेभ्यस्त्वामहं शरणं गतः इत्येतत् परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे स्थितोदके उपशान्तस्तथा जातो रुद्रः पापवशात्ततः एतत् पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे विमुक्तपापो ह्युपशान्तमूर्तिः सम्पूज्यते देववरः प्रसिद्धेः श्रीनारायण सहस्रनाम स्तोत्रम् श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुमवापिकाक्षेत्रे जातं योगेश्वरं प्रति
वीतिहोत्रो महायोगी वने योगेश्वरोऽभवत्। हिमाचले बदर्यांसं तपस्तेपेति दारुणं। सर्वयोगकलः प्रापं यथा शम्भुस्तथाभवत्। तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा। केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः। अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत्। ऊर्जा कृष्णाष्टमी जन्मं महोत्सवश्च यः कृतः। शारदापूजनाद्यं च अन्नकूटमहोत्सवः। एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ। आययौ कुङ्कुमवापी क्षेत्रे कृष्णनारायणं। सहस्ररूपधर्तासौ वीतिहोत्रः समाधिमान्। मार्गशीर्षतृतीयायाम् अश्वपट्टसरत्तटे सेतुमाश्रित्य च न्यग्रो दस्याधोधान्निजासनम्। सहस्ररूपधर्तासौ संकल्प्य निशसादः मम मूलस्वरूपं च गत्याश्लिष्येत रमापतिः। ततः सहस्ररूपैश्चाश्लिष्येन्मां स प्रभुः पुनः। ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे निवत्स्येत्य सदानुगः। मोक्षं प्रसादयिष्येत्र बदर्यानप्रयोजनं। न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः। यत्रात्मनो भवेत् पुष्टिर् येन तरति सागरम्। यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेञ्जनः। यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं। यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः। यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेञ्जनः। यस्माच्छिक्षामवाप्येते श्वर्यं च मत्कृतिं तथा। दिव्यभावमधिष्ठिष्ठेत् तं गुरुं त्वाश्रयेञ्जनः। गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः। लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा। औलिकिकेन शिष्येण लौकिका गुरवो धृताः। ममाप्यलौकिकः सोऽयं कर्तव्यो भगवान् गुरुः। यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते। माता गुरुर्हि जानुदा पिता गुरुर्हि बीजदः। अन्ये रक्षाकरः सन्ति देहस्य गुरवो हि ते। भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः। तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि। कलाकौशल्यशिक्षायां दातारो गुरवोऽपि च। त एते देहयात्राया भवन्ति गुरवः खलु। आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः। धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः। ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः। वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः। निर्मूलां वासनां कृत्वा परमेश प्रदर्शकः। आत्मनां परमात्मानं प्रापको दिव्यमोक्षदः। ब्रह्मलोकप्रेकश्च गुरुः श्रेष्ठतमो हि सः। गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम्। अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः। गमयत्यक्षरं धाम रमयत्यपि धामिना। गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः।
गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान साधुशीलो गुरुश्चापि नारायणः परो गुरुः भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः गुरोः साक्षात्कारयिता गुरुर्गुरुर्योत्रयः सः स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः गुरुः सर्वावताराणां सतीनां च सतां गुरुः ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्युवासिनां प्रजेशानां कर्मठानां भक्तानां च परो गुरुः गुरूणां यावतामग्र्यो नारायण गुरोर्गुरुः अनादि श्रीकृष्णनारायणः श्रीकृष्णवल्लभः श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां मया लब्धः समे पूर्णं करिष्यत्वेव मानसं निवत्स्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरं संचिन्त्येति वीतिहोत्रो धाममग्नः सहस्रधा सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे स्नातारो गुरुः परश्चर्यं कस्येमानि समानि वै रूपाणि केचागता वै योगिनोऽत्र सहस्रशः समवेशाः समदेहाः समागां सन्ति सदृशाः समकेशाः समद्यानाः समानपरिमाणकाः भ्रातरो वा भावन्त्येते धाममुक्त्वा भवन्ति वा बदरीवासिनो वापि श्वेतमुक्तः किमागताः शङ्करस्य गणः किं वा देवास्तापसरूपिणः साध्या वा देवता यद्वा मेरुवासा हि तापसाः क एते तु भवेयुर्वै चन्द्रास्या भास्करप्रभाः ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः न वदन्ति न पश्यन्ति न प्राणान् चालयन्त्यपि स्थिरमौनाः स्थिरचिता ईश्वराः स्युश्च केन्विमे इत्येवं तर्कयन्तो वै कुम्कुमवापीका जनाः सङ्घर्षो वै समायान्ति द्रष्टुं कुतूहलान्विताः केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते अस्य दर्शनलाभार्थं नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे तुना ते दृश्यतां गताः रुद्रा सहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो दृष्टुमायान्ति सद्वरं तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ति दिक्पालः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्रः सहस्रशः वैमानिकाः समायान्ति लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ति यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुगान्धर्वा यक्ष्या वा धनदाश्च वा चरणाः पर्वतवासा मुनयो वा वनस्थिताः परं सदृश्यमेवैषाम् अपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतां ये वाक्ये वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्देवयोगेन पुण्यवद्भिः सुभाग्यैः अवश्यमेषां विज्ञानं
शनेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः संघर्ष एव प्रपश्यन्ते सरस्तीरे सहस्रयोगिनस्तदा। अथ श्रीमद्बालकृष्णो नारायण गुरोर्गुरु समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दजानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समतोल्य समाहूय नाम्ना तं वीतिहोत्रकम् उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनां समाश्लिष्यद्धसस्तूर्णं स्वयं सहस्रधाभवत् समुत्थितेः सहस्रश्व रूपैराश्लिष्यदच्युतः ततस्तूर्णं हरिश्चैकस्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावच्छे बालकृष्णोऽपि बभूव ऋषभो गुरुः वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठापरः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषु वीतिहोत्रोऽपि च गुरु वृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरं त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परमेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्ण नारायण त्वं परमेश्वरः अवतारा ऋषभाद्यास्तं वेव श्रीपति विभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणं सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणं भूमा त्वं पुरुषसंज्ञः पुरुषोत्तम इत्यपि ब्रह्म विष्णु महेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान् महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनो कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानामन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चासि त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रयस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मनमथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ये ज्ञेयमेव त्वमेवासि परमेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं
शक्तिर्बलं त्वमेव च नीतिर्भक्तिर्वृषो रागो वैराग्यं च त्वमेव त्वं प्राणस्त्वं जीवनं च नेकधा चेकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमेश्वर्यं प्रभुत्वकं त्वं भोर्जलं भवास्तेजो नीलस्त्वं त्वं यथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं च क्षणात्रयम् त्वं परीक्षातितीक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाडयं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेव अहं त्वं वीतिहोत्रस्त्वं त्वं गुरोः ऋषभस्तथा तवेवांशकलावेश विभूति सृष्टिजं त्विदं यत् किञ्चिद्दृश्यते चापि भुज्यते लीलयेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिधं सदा दानमेव न तुन्यासं नापि कूसीदकं तथा यथेष्टविनियोगार्हं समर्पयामि मां त्वहम् इति स्तुत्वा राधिके सम्पातपादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थाय यदूर्ध्वकं समाश्रिष्य पुनर्हस्तौ दत्त्वा तस्य च मूर्धनि न्ययुक्तं वरलाभार्थं वीतिहोत्रं हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षं गमिष्यस्य शरं धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महर्तीर्थं ऋषभाख्यं सरोवरे वीतिहोत्राभिधं तीर्थं सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धं मोक्षदं शुभम् हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासं वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिं योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च राधिके तत्र संस्नान्नाश्मेष्यन्ति पातकम् आर्द्रं शुष्कं महस्त्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज्जलपानादपि द्रुतं तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलं ऋषभस्यालमयं कर्तुर्मम धामाक्षरं भवेत् इत्येवं भगवानाह राधिके तीर्थवैभवं पठनाश्रवणाच्चास्य भवेत् तत्तीर्थजं फलं नमस्तेस्तु जगन्नाथ देवदेव नमोऽस्तु ते वासुदेव नमस्तेस्तु बहुरूप नमोऽस्तु ते एकशृङ्ग नमस्तुभ्यं नमस्तुभ्यं वृषाकपे श्रीनिवास नमस्तेस्तु नमस्ते भूतभावन विश्वक्सेन नमस्तुभ्यं नारायण नमोऽस्तु ते ध्रुवध्वज नमस्तेस्तु सत्यध्वज नमोऽस्तु ते यज्ञध्वज नमस्तुभ्यं धर्मध्वज नमोऽस्तु ते तालध्वज नमस्तेस्तु नमस्ते गरुडध्वज वरेण्य विष्णो वैकुंठ नमस्ते पुरुषोत्तम नमो जयंत विजय जयानंता पराजित कृतावर्त महावर्त महादेव नमोऽस्तु ते अनाद्याद्यन्तमद्यान्त नमस्ते पद्मजा प्रिय पुरंजय नमस्तुभ्यं शत्रुंजय नमोऽस्तु ते शुभंजय नमस्तेस्तु नमस्तेस्तु धनंजय
सृष्टिगर्भो नमस्तुभ्यं शुचिस्रव पृथुस्रवः नमो हिरण्यगर्भाय पद्मगर्भाय ते नमः नमः कमलनेत्राय कालनेत्राय ते नमः कालनाभो नमस्तुभ्यं महानाभो नमो नमः वृष्टिमूल महामूल मूलावास नमोऽस्तु ते धर्मावास जलावास श्रीनिवास नमोऽस्तु ते धर्माध्यक्ष प्रजाध्यक्ष लोकाध्यक्ष नमो नमः सेनाध्यक्ष नमस्तुभ्यं कालाध्यक्ष नमोऽस्तु ते गदाधर श्रुतिधर चक्रधारिन् श्रियोधर वनमालाधर हरे नमस्ते धरणीधर आर्चिषेण महासेन नमस्तेस्तु पुरुष्टुतां बहुकल्प महाकल्प नमस्ते कल्पनामुख सर्वात्मन् सर्वगविभो विरिञ्चे श्वेतकेशव नीलरक्त महानील अनिरुद्ध नमोऽस्तु ते द्वादशात्मक कालात्मन् सामात्मन् परमात्मक व्योमकात्मक सुब्रह्मन् भूतात्मक नमोऽस्तु ते हरिकेश महाकेश गुडाकेश नमोऽस्तु ते मुञ्जकेश हृषिकेश सर्वनाथ नमोऽस्तु ते सूक्ष्म स्थूल महास्थूल महासूक्ष्म शुभंकर श्वेतपीताम्बरधर नीलवास नमोऽस्तु ते कुशेशय नमस्तेस्तु पद्मेशय जलेशय गोविंद प्रीतिकर्ता च हंस पीतांबर प्रिय अधोक्षज नमस्तुभ्यं श्रीरध्वज जनार्दन वामनाय नमस्तेस्तु नमस्ते मधुसूदन सहस्रशीर्षाय नमो ब्रह्मशीर्षाय ते नमः नमः सहस्रनेत्राय सोमसूर्यानलेक्षण नमश्चाथर्वशिरसे महाशीर्षाय ते नमः नमस्ते धर्मनेत्राय महानेत्राय ते नमः नमः सहस्रपादाय सहस्रभुजमन्यवे नमो यज्ञवराहाय महारूपाय ते नमः नमस्ते विश्वदेवाय विश्वात्मन विश्वसंभव विश्वरूप नमस्तेस्तु तत्तो विश्वमभूदिदं यग्रोधस्तं महाशाखस्तं मूलसुकुसुमार्चितः स्कन्दपत्राङ्कुरलता पल्लवाय नमोऽस्तु ते मूलं ते ब्राह्मणा ब्रह्मन् स्कन्दस्ते क्षत्रियः प्रभो वैश्याः शाखादलं शूद्रा वनस्पते नमोऽस्तु ते ब्राह्मणाः साग्नयो वक्त्राः दोर्दण्डः सायुधा नृपाः पार्श्वाद्विषश्चोर्युगाज्जाताः शूद्राश्च पादतः नेत्राद्वानुभूतुभ्यं पद्भ्यां भूः श्रोत्रयोर्दिशः नाभ्याय भूदन्तरिक्षं शशाङ्को मनसस्तव प्राणाद्वायुः समभवत् कामाद् ब्रह्मा पितामहः क्रोधात् त्रिनयनो रुद्रः शीर्णोद्योः समवर्तत इन्द्राग्निवदनात्तुभ्यं पशवो मलसम्भवाः ओषध्यो रोमसम्भूता विराजस्त्वं नमोऽस्तु ते पुष्पहास नमस्तेस्तु महाहास नमोऽस्तु ते ओङ्कारस्त्वं वषट्कारो वषटत्वं च स्वधा सुधा स्वाहाकार नमस्तुभ्यं हन्तकार नमोऽस्तु ते सर्वाकार निराकार वेदकार नमोऽस्तु ते त्वं हि वेदमयो देवः सर्वदेवमयस्तथा सर्वतीर्थमयश्चैव सर्वयज्ञमयस्तथा नमस्ते यज्ञपुरुष यज्ञभागभुजे नमः नमः सहस्रधाराय शतधाराय ते नमः भूर्भुवः स्वस्वरूपाय गोदायामृतदायिने सुवर्णब्रह्मदात्रे च सर्वदात्रे च ते नमः ब्रह्मेशाय नमस्तुभ्यं ब्रह्मादे ब्रह्मरूपधृक् परब्रह्म नमस्तेस्तु शब्दब्रह्म नमोऽस्तु ते विद्यास्त्वं वेद्यरूपस्त्वं वेदनीयस्त्वमेव च बुद्धिस्त्वमपि बोध्यश्च बोधस्त्वं च नमोऽस्तु ते होता होमश्च हव्यं च हूयमानश्च हव्यवाट् पाता पोता च पूतश्च पावनीयश्च ॐ नमः हन्ता च हन्यमानश्च ह्रियमाणस्त्वमेव च हर्ता नेता च नेतिश्च पूज्योग्रो विश्वधार्यसि सृक्स्रुव परधामासि कपालो लोखलोरणिः यज्ञपात्रारणेयस्त्वम् एकधा बहुधा त्रिधा यज्ञस्त्वं यजमानस्त्वम् ईड्यस्त्वमसि याजकः ज्ञाता गेयस्तथा ध्यानं ध्येयो धातासि तेश्वरः ध्यानयोगश्च योगी च गतिर्मोक्षो धृतिः सुखं योगाङ्गानि त्वमीशानः सर्वगस्त्वं नमोऽस्तु ते ब्रह्मा होता तथोद्गाता सामयूपोऽथ दक्षिणा
दीक्षा त्वं तं पुरोडाशस् त्वं पशुः पशुवाह्यसि गुह्यो धाता च परमः शिवो नारायणस्तथा महाजनो निर्यनः सहस्रार्केन्दुरूपवान् द्वादशारोऽथ षण्णाभिस्त्रिभ्यो द्विगयोस्तथा कालचक्रो भवानीशो नमस्ते पुरुषोत्तमा पराक्रमो विक्रमस्त्वं हयग्रीवो हरीश्वरः नरेश्वरोऽथ ब्रह्मेश सूर्येशस्त्वं नमोऽस्तुते अश्ववक्त्रो महामेधाः शम्भुः शुक्रः प्रभञ्जनः मित्रावरणमूर्तिस्त्वं ममूर्तिरनघः परः प्राग्वंशकायो भूतादिर्महाभूतोच्युतो द्विजः त्वमूर्ध्वकर्ता ऊर्ध्वश्च ऊर्ध्वरेता नमोऽस्तुते महापातकः त्वं च उपपातकः तथा अनीश सर्वपापेभ्यस्त्वामहं शरणं गतः इत्येतत् परमं स्तोत्रं सर्वपापप्रमोचनं महेश्वरेण कथितं वाराणस्यां पुरा मुने केशवस्याग्रतो गत्वा स्नात्वा तीर्थे स्थितोदके उपशान्तस्तथा जातो रुद्रः पापवशात्ततः एतत् पवित्रं त्रिपुरघ्नभाषितं पठन्नरो विष्णुपरो महर्षे विमुक्तपापो युपशान्तमूर्तिः सम्पूज्यते देववरः प्रसिद्धेः श्रीनारायण सहस्रनाम स्तोत्रम् श्रीकृष्ण उवाच शृणुत्वं राधिके चान्यं चमत्कारं श्रियः पतेः कुम्कुमवापिकाक्षेत्रे जातं योगेश्वरं प्रति वीतिहोत्रो महायोगी वने योगेश्वरोऽभवत् हिमाचले बदर्यांसं तपस्तेपेति दारुणं सर्वयोगकलः प्रापं यथा शम्भुस्तथा भवत् तेन योगप्रतापेन दृष्टा वै दिव्यचक्षुषा केतुमाले कृता यज्ञाः केनाटेऽपि कृता मखाः अमरीणां प्रदेशेषु कृतं यद्धरिणा तु तत् ऊर्जा कृष्णाष्टमी जन्मं महोत्सवश्च यः कृतः शारदापूजनाद्यं च अन्नकूटमहोत्सवः एतत् सर्वं दिव्यदृष्ट्या विज्ञाय परमेश्वरं काम्भरेयं बालकृष्णं द्रष्टुं साक्षादुपाययौ आययौ कुम्कुमवापि क्षेत्रे कृष्णनारायणं सहस्ररूपधरतासौ वीतिहोत्रः समाधिमान् मार्गशीर्षतृतीयायाम् अश्वपट्टसरत्तटे सेतुमाश्रित्य च न्यग्रो दस्याधोधान्निजासनं सहस्ररूपधरतासौ संकल्प्य निशसादः मम मूलस्वरूपं च गत्याश्लिष्येत रमापतिः ततः सहस्ररूपैश्चाश्लिष्येन्मां स प्रभुः पुनः ऋषभस्य कारयेन्ये सद्रुरोर्दर्शनं यदि तदाहं श्रीहरेरग्रे निवत्स्येत्य सदानुगः मोक्षं प्रसादयिष्येत्र बदर्यानप्रयोजनं न गुरोरपरस्यापि मोक्षदो हि गुरुर्यतः यत्रात्मनो भवेत् पुष्टिर् येन तरति सागरं यस्माच्चात्ममहाशान्तिस्तं गुरुं त्वाश्रयेञ्जनः यस्मात् पापविनाशश्च यस्मादज्ञाननाशनं यस्माद्वृत्तिनिरोधश्च वासनाक्षपणं यतः यस्मादात्मप्रकाशश्च तं गुरुं त्वाश्रयेञ्जनः यस्माच्छिक्ष्यामवाप्येते श्वर्यं च मत्कृतिं तथा दिव्यभावमधिष्ठिष्ठेत् तं गुरुं त्वाश्रयेञ्जनः गुरवो बहवः सन्ति लौकिकाश्चाप्यलौकिकाः लौकिकेन हि लोकस्थाः कार्या वै गुरवो यथा औलिकिकेन शिष्येण लौकिका गुरवो धृताः ममाप्यलौकिकः सोऽयं
कर्तव्यो भगवान् गुरुः यत्र सर्वं हि कर्तव्यं हरौ परिसमाप्यते माता गुरुर्हि जानुदा पिता गुरुर्हि बीजदः अन्ये रक्षाकरः सन्ति देहस्य गुरवो हि ते भाषाज्ञानकराश्चान्ये बान्धवाद्याश्च योषितः तथा शिक्षाकराश्चान्ये विद्यादानकरा अपि कलाकौशल्यशिक्षायां दातारो गुरवोऽपि च त एते देहयात्राया भवन्ति गुरवः खलु आत्मज्ञानप्रदो यस्तु विष्णुमन्त्रप्रदश्च यः धर्मवृत्तिप्रदो यश्च गुरुः श्रेष्ठो हि सम्मतः ब्रह्मस्थितिप्रदो यश्च योगसिद्धिप्रदश्च यः वैशारद्यप्रदो बुद्धौ गुरुः श्रेष्ठतरो हि सः निर्मूलां वासनां कृत्वा परमेशप्रदर्शकः आत्मनां परमात्मानं प्रापको दिव्यमोक्षदः ब्रह्मलोकप्रेकश्च गुरुः श्रेष्ठतमो हि सः गकारस्त्वन्धमज्ञानं रकारो ज्ञानमुज्ज्वलम् अज्ञानः ज्ञानदश्च गुरुर्गौरववान्मतः गमयत्यक्षरं धाम रमयत्यपि धामिना गुरुः सोऽयं मोक्षदाता नान्यः श्रेष्ठस्ततो गुरुः गुरुर्योगी ब्रह्मचारी धर्मी ज्ञानी विरागवान् साधुशीलो गुरुश्चापि नारायणः परो गुरुः भुक्तिदाता मोक्षदाता सर्वस्वदो हरिर्गुरुः गुरोः साक्षात्कारयिता गुरुर्गुरुर्योत्रयः सः स एव श्रीहरिश्चायं मुक्तानां परमो गुरुः गुरुः सर्वावताराणां सतीनां च सतां गुरुः ईश्वराणां तथा धाम्नां योगिनां सर्गसंविदां पूर्वेषां सृष्टिकर्तॄणां महर्षीणां द्विवासिनां प्रजेशानां कर्मठानां भक्तानां च परो गुरुः गुरूणां यावतामग्र्यो नारायण गुरोर्गुरुः अनादि श्रीकृष्णनारायणः श्रीकृष्णवल्लभः श्रीकृष्णवल्लभः स्वापि काम्भरेयः परात्परः श्रीमद्गोपालबालोऽयं स्वामी वै सर्वदेहिनां मया लब्धः समे पूर्णं करिष्यत्वेव मानसं निवत्स्यामि चरणेस्य प्राप्स्यामि धाम चाक्षरं सञ्चिन्त्येति वीतिहोत्रो धाममग्नः सहस्रधा सहस्ररूपवान् जातो दृष्ट्वा तं मानवास्तटे स्नातारो गुरुः परश्चर्यं कस्येमानि समानि वै रूपाणि केचागता वै योगिनोऽत्र सहस्रशः समवेशाः समदेहाः समागां सन्ति सदृशाः समकेशाः समद्यानाः समानपरिमाणकाः भ्रातरो वा भावन्त्येते धाममुक्त्वा भवन्ति वा बदरीवासिनो वापि श्वेतमुक्तः किमागताः शङ्करस्य गणः किं वा देवास्तापसरूपिणः साध्या वा देवता यद्वा मेरुवासा हि तापसाः क एते तु भवेयुर्वै चन्द्रास्य भास्करप्रभाः ध्यानयोगा योगिनो वा योगीश्वराः सहस्रशः न वदन्ति न पश्यन्ति न प्राणान् चालयन्त्यपि स्थिरमौनाः स्थिरचिता ईश्वराः स्युश्च केन्विमे इत्येवं तर्कयन्तो वै कुम्कुमवापीका जनाः सङ्घर्षो वै समायान्ति द्रष्टुं कुतूहलान्विताः केचिन्नमन्ति दृष्ट्वैव प्रशंसन्ति वदन्ति च प्रतापोऽयं बालकृष्ण कृपानाथस्य वर्तते अस्य दर्शनलाभार्थं
नित्यमायान्ति योगिनः अदृश्या ईदृशाः सर्वे तु नाते दृश्यतां गताः रुद्रासहस्रशश्चापि विष्णवश्च सहस्रशः सहस्रशोऽपि ब्रह्माणो दृष्टुमायान्ति सद्वरं तथा महर्षयो नित्यं पितरो देवतास्तथा साध्या विश्वे च मरुतो द्रष्टुमायान्ति नित्यशः तीर्थान्यपि समायान्ति दिक्पालः सृष्टिपालकाः अथवा पार्षदा दिव्या गोलोकादिनिवासिनः समायान्ति च वैकुण्ठ पार्षदा अपि नित्यशः ग्रहनक्षत्रताराश्च सूर्याश्चन्द्रः सहस्रशः वैमानिकाः समायान्ति लोकान्तरेभ्य आदृताः वालखिल्याः समायान्ति यद्वा ब्रह्मसभाद्विजाः किं वा भवेयुगान्धर्वा यक्ष्या वा धनदाश्च वा चरणाः पर्वतवासा मुनयो वा वनस्थिताः परं सदृश्यमेवैषाम् अपूर्वत्वं विगाहते ललाटे वैष्णवं पुण्ड्रं मस्तके तापसी जटा नेत्रमुद्रा योगपुष्टाः ख्यापयन्त्यंशमाच्युतां ये वाक्ये वा भवेयुस्ते साक्षात्कृता यदत्र ते अस्माभिर्देवयोगिनां पुण्यवद्भिः सुभाग्यैः अवश्यमेषां विज्ञानं क्षणेत्रैव भविष्यति इत्येवं ते वदन्तश्च प्रजाः संघर्ष एव प्रपश्यन्ते सरस्तीरे सहस्रयोगिनस्तदा अथ श्रीमद्बालकृष्णो नारायण गुरोर्गुरु समाययो सरस्तीरे सन्निधौ योगिनां तदा हार्दजानस्तदा तूर्णं प्रवीक्ष्य मूलरूपिणं समतोल्य समाहूय नाम्ना तं वीतिहोत्रकम् उत्तिष्ठेति करौ धृत्वा कृत्वा वक्षसि योगिनां समाश्लिष्यद्धसंस्तूर्णं स्वयं सहस्रधाभवत् समुत्थितेः सहस्रश्व रूपैराश्लिष्यदच्युतः ततस्तूर्णं हरिश्चैकस्वरूपः सम्बभूवः वीतिहोत्रोऽपि सहसा त्वेकरूपो व्यजायत आश्चर्यचकिता लोका जयशब्दान् प्रचक्रिरे तावच्छे बालकृष्णोऽपि बभूव ऋषभो गुरुः वृद्धः श्वेतजटायुक्तो विवस्त्रो धूलिधूसरः विचित्त इव चोन्मत्तो जितसर्वेन्द्रियो यतिः स्वभावतेजसा व्याप्तो ब्रह्मनिष्ठापरः पुमान् अप्राकृत इव त्वास्ते विमना इव देहिषु वीतिहोत्रोऽपि च गुरु वृषभं वीक्ष्य दण्डवत् चकार बहुधा तत्र तुष्टाव परमेश्वरं त्वं गुरुस्त्वं चान्तरात्मा ऋषभस्त्वं च योगिराट् योगेश्वरो भवानेव त्वं चेशस्त्वं परमेश्वरः त्वं मुक्तस्त्वं महामुक्तो मुक्तेश्वरो भवानपि अक्षरं त्वं भवान् ब्रह्म परब्रह्म भवानपि भगवान् कृष्ण एवासि कृष्णनारायणोऽसि च अनादि श्रीकृष्णनारायण स्त्वं परमेश्वरः अवतारा ऋषभाद्यास्तं वेव श्रीपति विभो राधापतिस्त्वमेवासि लक्ष्मीपतिस्त्वमेव च वासुदेवीपतिस्त्वं च नारायणीपतिस्तथा मुक्तपतिर्ब्रह्मपतिर्धामपतिस्त्वमेव च महाकालस्य हेतुस्त्वं महाविष्णोश्च कारणं सदाशिवस्य हेतुस्त्वं वैराजस्य च कारणं भूमा त्वं पुरुषसंज्ञः पुरुषोत्तम इत्यपि ब्रह्म विष्णुमहेशानां रुद्राणां सर्जको भवान् देवानां लोकपालानां पितॄणां सर्जको भवान्
महर्षीणां यतीनां च साधूनां सर्जकः सतां सतीनां कमलाद्यानां पतिः पाता च वै भवान् सुराणां मानवानां च पशूनां पक्षिणां तथा वल्लीनां च द्रुमाणां च सर्जकस्त्वं रसप्रदः कामधेनो कामवल्ली चिन्तामण्यादिसर्जकः यक्षरक्षः पिशाचानां सर्जकस्त्वं खचारिणां वारिजानां वनस्थानां भूगर्भाणां प्रसर्जकः दैत्यानां दानवानां च सर्जकस्त्वं जनार्दनः दीनानाथ दरिद्राणां रक्षकः पोषको भवान् आश्रितानामन्नदाता शरण्यश्चार्तिदेहिनां कामुकानां कामदाता सकामानां प्रपूरकः त्वं नारी त्वं नरश्चासि त्वं गर्भस्त्वं कुमारकः त्वं बीजं त्वं सस्यरूपस्त्वं पुष्पं फलमित्यपि त्वमिन्द्रस्त्वमिन्द्रयस्त्वं निद्रा त्वं जागरो भवान् त्वं सुषुप्तिर्महानन्दस्त्वं प्रीतिस्त्वं रतिस्तथा मनमथस्त्वं मनोजन्यो मनः संस्थो भवानपि ज्ञानं ज्ञाता ये ज्ञेयमेव त्वमेवासि परमेश्वर त्वं ऋतुस्त्वं दिनं रात्रिस्त्वमुद्योगो विरामकः त्वं विश्वासश्चाश्रयश्च त्वं माता च पिता गुरुः धनं धान्यं त्वमेवासिं शक्तिर्बलं त्वमेव च नीतिर्भक्तिर्वृषो रागो वैराग्यं च त्वमेवः त्वं प्राणस्त्वं जीवनं च नेकधा चेकधा भवान् प्रकाशस्त्वं प्रवृत्तिस्त्वं निरोधस्त्वं गुणात्मकः गुणातीतस्त्वमेवासि सर्वसिद्धिगुणाश्रयः आश्चर्यं त्वं चमत्कारस्त्वमेश्वर्यं प्रभुत्वकं त्वं भोर्जलं भवास्तेजो नीलस्त्वं त्वं यथा नलः त्वं खं त्वं मात्रकं त्वं च बुद्धिस्त्वं च षणात्रयं त्वं परीक्षातितीक्षा त्वं बुभुक्षा मुमुक्षता त्वं स्नेहस्त्वं ध्यानवृत्तिस्त्वं समाधिः परात्परः उपास्तिस्त्वं चित्तचैत्यं त्वं जाडयं त्वं तथाणुता त्वं साम्यं त्वं च वैषम्यं त्वमेव सर्वमेवः अहं त्वं वीतिहोत्रस्त्वं त्वं गुरोः ऋषभस्तथा तवेवांशकलावेश विभूति सृष्टिजं त्विदं यत किञ्चिदृश्यते चापि भुज्यते लीलयेऽपि च यस्माद्यत्र च येनापि यदर्थं च त्वमेव सः तस्मै कृष्णाय नाथाय ब्रह्मणे परब्रह्मणे समर्पयामि चात्मानं वीतिहोत्राभिधं सदा दानमेव न तुन्यासं नापि कूसीदकं तथा यथेष्टविनियोगार्हं समर्पयामि मां त्वहम् इति स्तुत्वा राधिके सम्पातपादयोर्हरेः वीतिहोत्रश्चाथ कृष्णस्तमुत्थाय यदूर्ध्वकं समाश्लिष्य पुनर्हस्तौ दत्त्वा तस्य च मूर्धनि न्ययुक्तं वरलाभार्थं वीतिहोत्रं हरिर्यदा वीतिहोत्रस्तदा प्राह स्थास्येऽत्र तव पादयोः अन्ते मोक्षं गमिष्यस्य शरं धाम तव प्रभो देहि वासं सदा चात्र तथास्तु वाच वै हरिः राधिके तन्महर्तीर्थं ऋषभाख्यं सरोवरे वीतिहोत्राभिधं तीर्थं सहस्रयोगितीर्थकम् एवं नाम्ना तदेवासीत् प्रसिद्धं मोक्षदं शुभम् हरिर्बभूव सहसा बालकृष्णस्वरूपधृक् प्रययौ च निजावासं वीतिहोत्रस्तटे स्थितः वटवृक्षं समाश्लिष्य तापसो जनदर्शनः तत्र तीर्थे कृतस्नानाः प्राप्स्यन्ति परमां गतिं
योगसिद्धिमवाप्स्यन्ति योगाभ्यासं विनापि च। राधिके तत्र संस्नान्नाश्मेष्यन्ति पातकम् आर्द्रं शुष्कं महस्त्वल्पं परपीडाकरं च यत् सर्वं नश्यति पापं तज्जलपानादपि द्रुतं। तत्रान्नदानतः स्यात्तु वाजिमेधसमं फलम् ऋषभस्यालमयं कर्तुर्मम धामाक्षरं भवेत्। इत्येवं भगवानाह राधिके तीर्थवैभवं पठनात् श्रवणाच्चास्य भवेत् तत्तीर्थजं फलम्।